योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। ॐ शान्ति शान्ति शान्तिः। परमश्रद्धेयाः परमपूज्याः अनवरतस्मरणीयाः एतस्य प्रभासतीर्थस्य श्रावणमासस्य च अधिष्ठातारः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्रीसोमनाथचरणाः भगवन्तः पुराणपुरुषोत्तमाः भगवन्तः रसराजप्रभवः अस्माकं सद्गुरवः पूज्याः गुरवः तथा च शास्त्रप्रणयिनः विद्याव्यासङ्गिनः श्रवणभक्तिनिष्ठाः संस्कृतभाषानुरागिणः सद्ग्रन्थं सेवमानाः उपासकाः भवन्तः सर्वेपि सज्जनाः स्वजनाश्च। भगवतः पुराणपुरुषोत्तमस्य कृपाप्रसादेन विभोर्वात्सल्येन अद्य पुनरेकवारम् अस्माभिः श्रावणमासे शुक्लपक्षे द्वादश्यां बुधवासरे एतदनुसारम् ऑगस्ट मासस्य 6 दिनाङ्के 25-उत्तर-द्विसहस्रतमे वर्षे विद्याव्यासङ्गं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां वाणीं गातुं श्रोतुं च अवसरः सम्प्राप्तः। इदमस्ति अस्माकं सर्वेषां परमं सौभाग्यम्। अत्रावसरे भवत्सुविराजमानं परमात्मानं नत्वा भवतां समेषाम् एकतन्त्रेण स्वागतं च कृत्वा पुनरेकवारं मङ्गलाचरणपूर्वकं विवेकचूडामणिं मिलित्वा तस्य उपासनां कुर्मः। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। भगवत्पादाः अहं पदार्थस्य निरूपणं कृत्वा प्रेरयन्ति उपदिशन्ति। अहं पदार्थः कः? कोऽयम् अहं पदार्थः? तर्हि अस्माभिः ज्ञातं यद् अयम् अहङ्कारः द्विविधः वर्तते। अहं द्वयोः स्थानयोः आगच्छति। ब्रह्मणि लीनता आगच्छति, तस्मिन् समयेपि अहं पदस्य प्रयोगः भवति। एवं च सर्वथा तस्मात् भिन्ना स्थितिः भवति, तस्मिन् समयेपि अहं पदस्य स्थितिः भवति। किन्तु अत्र स्वार्थभावनया अस्ति वा परमार्थभावनया? मनुष्यः व्यष्ट्यां जीवति वा समष्ट्यां जीवति? तेनाधारेण निर्णयः भवति यदत्र अहं पदस्य प्रयोगः केन व्याजेन, केन प्रकारेण, केन कारणेन सञ्जातः वर्तते। तर्हि अस्माभिः श्लोकस्य चर्चा क्रियते। सः श्लोकः अस्ति अहं पदार्थस्त्वहमादिसाक्षी नित्यं सुषुप्तावपि भावदर्शनात्
ब्रूते ह्यजो नित्य इति श्रुति स्वयं तत्प्रत्यगात्मा सदसद्विलक्षणः। अहम पदार्थः तु अहम आदिसाक्षी। अत्र ब्रह्मतत्त्वं यत् कथयति अहम आदिसाक्षी अस्मि अहम पदार्थस्य, स एव अहम पदार्थः, यह आदिसाक्षी अस्ति। जागृतावस्थायाम् अर्थात मनुष्यः यदा पूर्ण प्रबुद्धः भवति, पूर्णरीत्या जागृतः भवति, न केवलं निद्रायाः जागृतः भवति, अपितु आभ्यन्तरजगतः यः जागृतः सञ्जातः अस्ति, तदर्थमपि अहं पदार्थः भिन्नः। एवं च यः निद्रावस्थायां तु अस्ति एव, किन्तु जागृतावस्थायामपि केषाञ्चित् जनानां निद्रा भवति, अर्थात् तेषां भ्रमः भवति यदहं जागृतः अस्मि, तस्मिन् समयेपि अहं पदार्थः भवति। किन्तु अत्र कस्य अहं पदार्थस्य निरूपणं कृतमस्ति, तर्हि यः अहं पदार्थः पारमार्थिकः अस्ति। शास्त्रैः यः स्वीकृतः अस्ति अहं पदार्थः, ब्रह्मतत्त्वं परमात्मा यस्मिन् समये स्वस्य विषये वदति तस्य अहं पदार्थस्य निरूपणं वर्तते। यथा एकोऽहं बहुस्यां प्रजायै इति अस्माभिः ज्ञातम्। तर्हि अनुभूतेः एका कक्षा भवति, तस्यां कक्षायां यः स्थितः वर्तते सा कक्षा येन सम्प्राप्ता वर्तते, तदर्थं यः प्रयोगः कृतः अस्ति सः अहं पदार्थः अत्र वर्णितः वर्तते। अहं पदार्थः तु अहम आदिसाक्षी, अर्थात प्रथमवारं परमात्मना जीवात्मने उपदेशं दातुं यत्र यत्र अहम पदार्थस्य प्रयोगः कृतः वर्तते, तस्य अहम पदार्थस्य निरूपणं भगवत्पादाः प्रकुर्वन्ति। अहमेवासमेवाग्रे नान्यद्यत् सदसत्परं पश्चादहं यदेतच्च यो वसिष्येत सोऽस्म्यहम्। एतस्मिन् श्लोके कतिवारम् अहं पदम् आगच्छति, येन पाठः क्रियते सः ज्ञातुं शक्नोति। अहमेवासमेवाग्रे एकवारं, नान्यद्यत् सदसत्परं पश्चादहं यदेतच्च यो वसिष्येत सोऽस्म्यहम् इति वारत्रयम्। तर्हि चतुश्लोकी भागवते परमात्मना स्वनिरूपणं स्वपरिचयः केन प्रकारेण प्रदत्तः। अत्र चत्वारः श्लोकाः सन्ति, किन्तु अन्येषां त्रयाणाम् अत्र सङ्गतिः नास्ति। पश्चात् मायायाः स्वरूपं, जगतः स्वरूपं, जीवात्मनः स्वरूपं तत्सर्वं वर्णितमस्ति, किन्तु अहं पदार्थस्य निरूपणं यत्र कर्तव्यमस्ति तत् तत्र कृतं वर्तते, तस्मिन् श्लोके कृतमस्ति। अहमेवासमेवाग्रे, अहम एव आसम। यदा मनुष्यः अनुभूतिं करोति तस्मिन् समये तस्य अहम पदार्थः भिन्नः भवति। यथा रात्रौ प्रगाढ निद्रायां कश्चित् स्वपीति, प्रातः जागरणं भवति, अन्यस्मै न कथयति, किन्तु स्वयं अनुभवं करोति वा अनुभूतिं करोति यद् रात्रौ अहं सुखम् अस्वाप्सम्, बहु सुखपूर्वकं मया निद्रा लब्धा, सुखपूर्वकम् अस्वाप्स्वम् इति वाक्यं प्रयुक्तं वर्तते उपनिषत्सु। निद्रावस्थायाः का अनुभूतिः? तर्हि मया स्वप्नाः न विलोकिताः, अहं जागृतः नासम्, सुखपूर्वकं निद्रा लब्धा इति सुखमहम् अस्वाप्सम्। तर्हि तत्रापि अहम् इति पदं प्रयुक्तं वर्तते। तर्हि मनुष्यः प्रगाढ निद्रायां सुप्तः अस्ति, तस्मिन् समये सर्वं विस्मरति, किन्तु तथापि प्रातः जागरणान्ते स एव वदति
येन प्रगाढ निद्रा लब्धा वर्तते स एव वदति अहम वा सुखमहम अस्वाप्सम्। तर्हि तत्र अहम पदं प्रयुक्तं वर्तते। कश्चित् साक्षी अस्ति प्रगाढ निद्रायाः अपि। वयं तु अज्ञानिनः नाम जीवात्मा अज्ञानी अस्ति, परमात्मा पूर्णज्ञानी अस्ति। तर्हि अज्ञाने इदं ज्ञानं कथं स्यात् यदहं रात्रौ सुखपूर्वकं प्रगाढनिद्रायां सुप्तः आसमिति अनुभूतिः केन कारिता वा केन कृता। तर्हि सा अनुभूतिः येन कृता वर्तते, सा अनुभूतिः येन कारिता वर्तते, तदर्थम् अहं पदार्थः तत्र प्रयुक्तः अस्ति इति एकम्। अहम पदार्थस्त्वम् अहम आदिसाक्षी। आदिसाक्षी अर्थात भगवद्गीतायां यथा उक्तं वर्तते यत् जीवात्मना, भगवद्गीतायां नाम अस्माकं शास्त्रेषु बहुधा प्रयुक्तं वर्तते यत् साक्षीभावेन स्थातव्यम्। तर्हि साक्षिणामपि साक्षी कः वर्तते? अहम पदार्थः। सः अहं पदार्थः कः? परमात्मा कथयति, ब्रह्मतत्त्वं कथयति। विभुः वक्तुं शक्नुयात् यत् अहम् आदिसाक्षी। कारणं सः विशेषतः सर्वेषां जीवानां पालनं पोषणं रक्षणं विदधाति इति कृत्वा सः वक्तुं शक्नोति। विशेषरूपेण सर्वान् जीवान् बिभर्ति इति विभुः। तर्हि सः सर्वेषामपि जीवानाम् आदिसाक्षी अस्ति। यथा उदाहरणार्थं कथयामि, यदा अस्माभिः स्वस्मै अहं शब्दस्य प्रयोगः क्रियते चेत् सः अहं शब्दः सर्वथा उचितः नास्ति। यदि जीवात्मा विचारयति, यदि मनुष्यः विचारयति यद् यथा परमात्मा साक्षी अस्ति तद्वद् अहमपि साक्षी अस्मि, तर्हि अत्र मह्यमपि अहं शब्द उचितः एव वर्तते, न केवलं परमात्मने उचितः अयं शब्दः। तर्हि अत्र एकः भावः तादृशः अस्माभिः स्वीकर्तव्यः भवति यत् पृथिव्यां यावन्तः जीवाः सन्ति तेषां सर्वेषामपि जीवानां पालनं पोषणं योगक्षेमम् इत्यादिकं सर्वं परमात्मा चालयति। तर्हि सः परमात्मा ईश्वरः ब्रह्म सः आदिसाक्षी अस्ति इति कृत्वा सः वक्तुं शक्नोति यद् इतोपि भूतले अनेन जीवेन भोजनं न प्राप्तं मया, तदर्थं काचित् व्यवस्था कर्तव्या वर्तते। तर्हि तावत्कालपर्यन्तं विचारयितुं स एव समर्थः अस्ति। तत्र अस्माकं सामर्थ्यं नास्ति। वयं न जानीमः यत् 84 लक्षपरिमिताः योनयः सन्ति, तासु सर्वासु योनिषु सर्वैः अद्य भोजनं लब्धम्। अस्माभिस्तु स्वगृहे अपि केन भोजनं प्राप्तं केन न प्राप्तं, कस्य उपवासः अस्ति कस्य भोजनम् अवशिष्टम् अस्ति तदपि वयं पूर्णरीत्या न जानीमः, वा अस्माकं कुटुम्बपरिवारे वयं न जानीमः। तर्हि सर्वेषां जीवानां तु का कथा? परमात्मा तु तावत् चिन्तां करोति यावद् एका पिपीलिका अपि भोजनं न प्राप्नोति, तावत् कालपर्यन्तं तस्य चिन्ता चलति। कारणं तेन दायित्वं स्वीकृतमस्ति। सः स्वयं वदति। किं वदति? तर्हि भगवद्गीतायां परमात्मा उक्तवान् अस्ति, अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् इत्यत्रापि अहं पदं प्रयुक्तम्, अतः अहं स्मरामि। तर्हि तद् अहम् इति अहं पदेन कः ग्राह्यः? तत्र कर्तृपदं कस्मै प्रयुक्तं वर्तते? तत्र अहम् इत्यस्य कर्ता कः? तर्हि परमात्मा स्वयं ब्रह्म स्वयं विभुः अस्ति तत्र विराजमानः। सः वदति अहं योगक्षेमं वहामि इति तत्र उक्तं तेन वर्तते, परमात्मना उक्तमस्ति। यदि केनचित् न प्राप्तमस्ति चेत् एकस्मात् स्थानात् भोजनं प्राप्य तत्र प्रापयति भोजनं, वहति। यथा कश्चित् भारवाहकः भारं वहति तद्वत् परमात्मा स्वकीयं तद् दायित्वं वहति। एवं च तेन स्वीकृतमस्ति।
एवं च तत्र आदौ एकः शब्दः प्रयुक्तः वा एकं वाक्यं प्रयुक्तम् अनन्याश्चिन्तयन्तो माम् अनन्यभावेन यः मम चिन्तनं करोति तर्हि 84 योनिषु एकः मनुष्यः तादृशः अस्ति यः अनन्यभावेन परमात्मना भजनं कर्तुं शक्नुयात्। अन्ये ये केचन जीवाः सन्ति ते जीवाः कदापि भोक्तुम् उपविशन्ति वा भोजनं प्राप्नुवन्ति तस्मिन् समये ते जीवाः तु अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम् इति न वदन्ति ते जीवाः। सहना भवतु सहनो भुनक्तु इति ते न वदन्ति। अन्नं ब्रह्मा रसो विष्णु भोक्ता देवो महेश्वरः एवं ज्ञात्वा नरो भुङ्क्ते सुन्नदोषैर्न लिप्यते इति ते जीवाः न वदन्ति। तर्हि मनुष्यः वक्तुं शक्नुयात् अनन्यभावेन स्मरणं यः करोति तस्य योगक्षेमम् अहं चालयामि। तर्हि मनुष्यस्य एव भोजनं चालयितुं शक्नोति सः। कारणं मनुष्य एकः एव तादृशः जीवः अस्ति यः अनन्यभावेन परमात्मना भजनं कर्तुं शक्नुयात्। अन्ये चटकाः पिपीलिकाः पक्षिणः पशवः ते सर्वेपि उदाहरणार्थं यथा वने कश्चित् सिंहः बहु परिश्रमपूर्वकम् एकं मृगं प्राप्नोति तस्य उपरि प्रहारं कृत्वा मृगः व्यापादितः मारितः पश्चात् यदा सः सिंहः तस्यैव मृगस्य भोजनाय उपविशति चेत् आदौ सः सिंहः प्रार्थनां न करोति भोजनप्रार्थनां न करोति अन्नं ब्रह्मा रसो विष्णु इति न वदति। तर्हि अहं पदम् अत्र अहं पदार्थस्य निरूपणं वा विवेकचूडामणिग्रन्थस्य निरूपणं भगवत्पादैः अन्येभ्यः जीवेभ्यः कृतमस्ति इति न किन्तु मनुष्याय कृतमस्ति। सः अवगन्तुं शक्नोति इति कृत्वा तेन अवगन्तव्यमस्ति यद् अत्र अहं पदेन आदिसाक्षी परमात्मा अस्ति इति। अन्ये जीवाः न जानन्ति यत् परमात्मना योगक्षेमस्य दायित्वं स्वीकृतमस्ति इति कृत्वा अद्य अहं भोजनं प्राप्तवान् इति अन्यः जीवः न विचारयति। किन्तु वयं विचारयितुं क्षमाः कारणं तादृशी वैचारिकी शक्ति परमात्मना अस्मासु स्थापिता वर्तते विवेकबुद्धिः परमात्मना दत्ता वर्तते अतः अस्माभिः एतस्य अनुभूतिः कर्तव्या वर्तते अन्येभ्यः जीवेभ्यः नास्ति। तर्हि एका स्थितिः तादृशी आसीत् यत् भगवान् बुद्धः यस्मिन् समये प्रवचनाय उपविशति स्म तस्मिन् समये अन्येपि जीवाः खगाः तत् प्रवचनं श्रोतुम् आगच्छन्ति स्म। एवं च तेषां पक्षिणां या भाषा भवति तस्यां भाषायां तत् प्रवचनं परिवर्तितं भवति स्म। यथा वर्तमानकाले वयं पश्यामः एकं यन्त्रम् आगच्छति तस्मिन् यन्त्रे अस्माभिः भाषाविषये किमपि तत्र कृत्वा यदि स्थाप्यते चेत् वयं गुर्जरभाषया वदामः वा संस्कृतभाषया वदामः अन्यस्यां भाषायां तत् परिवर्तितं भवति तस्यामेव भाषायां श्रूयते। तादृशानि यन्त्राणि इदानीम् अस्माभिः निर्मितानि प्राप्तानि सन्ति। तर्हि तत् करणे निधाय अस्माभिः श्रूयते चेत् अन्यः कश्चित् जनः कन्नडभाषायां वदति किन्तु किं वदति इति अत्र अस्माभिः गुर्जरभाषायां यदि सम्यक् प्रकारेण संस्थापितमस्ति चेत् भवतु सः कन्नडभाषायां वदति किन्तु अस्माभिः गुर्जरभाषया श्रोतुं शक्यते। तादृशी व्यवस्था मनुष्येण कृता वर्तते। किन्तु तस्मिन् समये भगवान् बुद्धः यस्मिन् समये प्रवचनम् अकरोत् तस्मिन् समये तत्र खगाः पक्षिणः पशवः अपि तत् प्रवचनं श्रोतुम् आगच्छन्ति स्म। एवं च ते सर्वेपि स्वस्यां भाषायां सर्वं शृण्वन्ति स्म। तर्हि महापुरुषाणां तु काचित् तादृशी दशा भवति अवस्था भवति इति कृत्वा ते कर्तुं प्रभवन्ति। एवं च ये जीवाः श्रोतुम् आगताः सन्ति ते अस्माभिः विचार्यन्ते यत् ते जीवाः खगाः सन्ति पशवः सन्ति किन्तु कदाचित् ते योगभ्रष्टा आत्मानः स्युः इति कृत्वा ते श्रोतुं प्रभवन्ति। तर्हि अस्माभिः अत्र विचारः कर्तव्यः अस्ति यद् आदिसाक्षी अर्थात अहम पदार्थः यस्मै प्रयुक्तः वर्तते सः आदिसाक्षी। आदिसाक्षी अर्थात
सृष्टेः आविर्भावः प्रथमवारं यदा सञ्जातः तस्मिन् समये कया रीत्या सृष्टेः आविर्भावः जातः तस्यापि कश्चिदेकः आदिसाक्षी अस्ति। तदर्थम् अत्र अहं पदार्थः प्रयुक्तः वर्तते। अस्माभिस्तु ज्ञातं वर्तते यत् यदा सूर्यस्य उदयः भवति तस्मिन् समये कमलं विकसितं भवति, किन्तु साक्षात् कमलम् उपगम्य अस्माभिः तत्रैव स्थीयते यद् अद्य अहं प्रातःकाले कमलं सम्प्राप्य अहं द्रष्टुम् इच्छामि यद् कया रीत्या सूर्यस्य उदयेन सूर्यस्य किरणैः एतस्य कमलस्य विकासः भवति, इदं पुष्पं विकसितं भवति, तद् मया द्रष्टव्यमस्ति। बहु ध्यानपूर्वकं तत्र उपविश्य सर्वं पश्यामः चेदपि ज्ञातुं न प्रभवामः यत् कया रीत्या इयं प्रक्रिया भवति, केन प्रकारेण सः करोति। यदा सूर्यास्तः भवति तस्मिन् समये पुनः तद् संकुचितं भवति, पुष्पं केन प्रकारेण भवति। पुनश्च चन्द्रस्य उदयेन कुमुदपुष्पं विकसितं भवति। तर्हि दिवसे सूर्यस्य उदयेन केवलं कमलं विकसितं भवति, कुमुदपुष्पं विकसितं न भवति। रात्रौ चन्द्रस्योदयेन कुमुदपुष्पं विकसितं भवति, कमलं विकसितं न भवति। तर्हि एतादृशी अवस्था केन स्थापिता तत्र सूर्यमुखी इति एकं पुष्पं वर्तते। यत्र यत्र सूर्यः भवति तत्र तत्र तस्य पुष्पस्य मुखं भवति। तर्हि कः पुष्पं चालयति? यद् इदानीं पूर्वस्यां दिशि सूर्यस्य उदयः वर्तते इति कृत्वा सूर्यमुखी पुष्पं पूर्वस्यां दिशि मुखं कृत्वा तिष्ठति। तस्य पुष्पस्य नाम एव वर्तते सूर्यमुखी। सूर्यं प्रति मुखम् अस्ति यस्य सः वा यस्य तत् पुष्पमिति वक्तव्यमस्ति इति धिया। सूर्यस्य दिशि मुखम् अस्ति यस्य तत् इति सूर्यमुखी पुष्पम्। यथा यथा सूर्यस्य गतिः भवति तथा तथा तस्य पुष्पस्यापि गतिः भवति। तर्हि तां गतिं कः चालयति? केन कारणेन, केन व्याजेन सा गतिः, कया रीत्या सा गतिः भवति, कः कारयति, कः करोति? अहं साक्षी इत्यत्र उक्तम्। अहं पदार्थस्त्वहमादि साक्षी। तर्हि अस्माभिः कदाचित् तत्र सम्यक् प्रकारेण ध्यानपूर्वकं स्थीयते यत्र सूर्यमुखी पुष्पं वर्तते। तर्हि यथा यथा सूर्यस्य गतिः तथा तथा तस्य पुष्पस्यापि गतिः बहु ध्यानपूर्वकं वयं तत्र पश्यामः, किन्तु तथापि तत् पुष्पं कः चालयति, तत् पुष्पं कः वारयति, दिशासूचनं कः करोति? यः करोति सः अहं पदार्थः। अतः उक्तम् अहं पदार्थस्त्वहमादिसाक्षी। तु अहम् आदिसाक्षी। अत्र तु इति अव्ययपदेन निश्चितं निर्धारणं कृतं वर्तते, स एव आदिसाक्षी वर्तते। तस्य आदिसाक्षिणः अहं पदार्थस्य अत्र निरूपणं कृतं वर्तते। अहं पदार्थस्त्वहमादिसाक्षी नित्यम् एवं च नित्यरूपेण विराजते। सुषुप्तावपि भावदर्शनात्। सुषुप्तावस्थायामपि साक्षिरूपेण स एव भवति। सुषुप्तावस्थायां साक्षिरूपेण स एव भवति। अतः वयं वदामः प्रातः जागरणान्ते किं वदामः? सुखमहमस्वाप्सम् इति वयं वदामः। सुखमहमस्वाप्सम्। अहं सुखपूर्वकं रात्रौ सुप्तवान् आसम् वा सुप्तवती आसम्। रात्रौ निद्रावस्थायाम् अस्माकं ज्ञानं न भवति। भवतु अस्मासु शब्दरूपाणां धातुरूपाणां ज्ञानमस्ति, संस्कृतविषये अस्माकम् अभ्यासः चलति इति ज्ञानं भवति। अहं पुरुषः अस्मि वा स्त्री अस्मि इति जागृतावस्थायां ज्ञानं भवति, किन्तु रात्रौ सुषुप्तावस्थायाम् एतेषु ज्ञानेषु एकमपि ज्ञानं न भवति। यदा भारते अस्मि वा विदेशे अस्मि, पर्यङ्के अस्मि वा भूतले अस्मि, पुरुषः अस्मि वा नारी अस्मि, ज्ञानी अस्मि वा अज्ञानी अस्मि, धनाढ्यः अस्मि वा दरिद्रः अस्मि, पूर्वस्यां दिशि मम मस्तकं वर्तते वा पश्चिमदिशि अस्ति, किमपि ज्ञानं नास्ति, एकमपि ज्ञानं नास्ति। तादृशी अवस्था अस्माभिः प्राप्ता, प्रगाढ निद्रावस्था प्राप्ता। तथापि जागरणान्ते एकं ज्ञानं भवति यद् रात्रौ अहं सुखमस्वाप्सम्, सुखपूर्वकं रात्रौ अहं सुप्तवान्। तर्हि तद्ज्ञानं कः कारयति? केन कारणेन तद्ज्ञानं भवति? तर्हि अहं पदार्थः। तत्र अहं पदार्थः अस्ति इति।
ब्रूते यजो नित्य इति श्रुति स्वयं, अत्र श्रुति स्वयं इति ब्रूते, एतस्मिन् विषये स्वयं वेदः वदति। किं वदति? अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे। भगवद्गीतायाः इदं वचनं तु अस्त्येव, किन्तु कठोपनिषदि अपि अस्ति। तर्हि तत्र कठोपनिषदः सन्दर्भं दत्त्वा भगवत्पादाः कथयन्ति, कारणम् उपनिषद् अपि श्रुतिः, वेदवचनं, वेदान्तवाक्यम्, अर्थात् तत्र मन्त्राः सन्ति, न तु श्लोकाः उपनिषत्सु। तर्हि उपनिषत्सु एका उपनिषत् कठोपनिषत्, तत्र च अयं भागः, ततः अंशः स्वीकृतः। एवं च भगवत्पादाः कथयन्ति ब्रूते। किं ब्रूते? तर्हि ब्रूते अजः नित्यः। अत्र नित्य इत्यत्र विसर्गः अस्ति, किन्तु अग्रे स्वरत्वात् विसर्गस्य लोपः। अजो नित्यः इति श्रुतिः स्वयं ब्रूते। ब्रूते इति क्रियापदं कुत्र प्रयोक्तव्यं? श्रुतिः ब्रूते। तर्हि श्रुतिः किं ब्रूते? अजो नित्यः इति ब्रूते। अजो नित्य इत्यनेन कः भावः? तर्हि अजो नित्य इत्यनेन भावः अजः अर्थात् अजन्मा, यस्य जन्मनः अन्यत् किमपि कारणं नास्ति। विराट, न तु विराट अपि तु स्वराट, स्वस्मिन्नेव राजते इति स्वराट, पश्चादग्रे गत्वा विराट, एतादृशः भावः तत्र गुम्फितः अस्ति। तर्हि अत्र अज शब्देन कः भावः स्वीकर्तव्यः? तर्हि अजो नित्यः, सः अजः, तस्य जन्मनः किमपि कारणं नास्ति, तस्य काचिद् माता नास्ति, कश्चित् पिता नास्ति, तथापि तस्य आविर्भावः सञ्जातः। अर्थात् तर्हि शास्त्रयोनित्वात्, अस्माभिः शास्त्रेण ज्ञातम्, अर्थात् शास्त्रद्वारा अस्माभिः ज्ञातं। किं ज्ञातं? कस्य किं कारणमस्ति, किन्तु तस्य आदिकारणस्य किमपि कारणं नास्ति इति कृत्वा सः ईश्वरः सर्वेषामपि कारणानाम् आदिकारणमस्ति, तस्य कारणं किमपि नास्ति, कोऽपि नास्ति, सः स्वयं वर्तते, स्वस्य कारणं। माया प्रसृता भवति तेन, किन्तु तस्य आविर्भावः केनापि न भवति। अस्माकं जन्मनः कारणम् अस्माकं पितरौ भवितुम् अर्हतः, किन्तु यः परमपिता अस्ति तस्य जन्मनः कारणम् अन्यः कश्चित् जनः, जीवः, काचिद् माता, कश्चित् पिता नास्ति, स्वयमेव वर्तते। तर्हि ब्रूते यजो नित्य इति श्रुति स्वयं तत्प्रत्यगात्मा सदसद् विलक्षणः। अन्ते च पुनः उक्तं तत्प्रत्यगात्मा, सर्वेषां साक्षीभूतः अयं वर्तते, सर्वेषु आत्मतत्त्वरूपं तस्य स्वरूपं वर्तते। समोहं सर्वभूतेषु, तर्हि तत्रापि समोहम् इति अहं पदं तत्र प्रयुक्तं। तर्हि तत्र अहं पदेन किं स्वीकर्तव्यं? यदि अवसरः मिलति चेत् भवद्भिः अद्य, भवद्भिः नाम अस्माभिः, न केवलं युष्माभिः, भगवद्गीतायाः 10मोऽध्यायः अस्माभिः पठनीयः। कुत्र कुत्र केन रूपेण, केन स्वरूपेण सः वर्तते, तर्हि सः सर्वं वदति। द्वन्द्वः सामासिकस्य च अक्षराणाम् अकारोऽस्मि, तर्हि अत्र अकारोऽस्मि इति अस्मि पदेन, अस्मि क्रियापदेन किं स्वीकर्तव्यम्? अहं कर्तृपदं स्वीकर्तव्यं। तद् अहं कर्तृपदं कस्मै प्रयुक्तं? यस्मै प्रयुक्तं सः आदिसाक्षी, सः अहं पदार्थः। तर्हि एवं प्रकारेण अस्माभिः तत्सर्वं स्वीकर्तव्यमस्ति। तर्हि भगवद्गीतायां यत्र यत्र उक्तमस्ति वेदानां सामवेदोऽस्मि वा वेदानां सामवेदोऽहं, तर्हि एवं प्रकारेण तत्र अहं वा अस्मि इति क्रियापदेन अहं कर्तृपदं, तर्हि तेषु सर्वेषु स्थानेषु अहम् इति पदेन यः पदार्थः स्वीकर्तव्यः वर्तते आदिसाक्षिरूपेण, सः अजः, सः नित्यः, सः शाश्वतः, सः पुराणः, अहं पदार्थः, प्रत्यगात्मा। प्रत्यगात्मा नाम सर्वेषु जीवेषु वर्तते। विद्या विनय संपन्ने ब्राह्मणे गविहस्तिनि शुनिचैव स्वपाके च पंडिताः समदर्शिनः। आत्मनः स्वरूपं सर्वेषु जीवेषु समान रूपेण वर्तते इति कृत्वा
शरीरेण सर्वे भिन्नाः, व्यवहारेण सर्वे भिन्नाः, भाषया सर्वे भिन्नाः, किन्तु आत्मतत्त्वदृष्ट्या विलोक्यते चेत् सर्वे समानाः इति कृत्वा हनुमन्तं स्मरामि। भगवन्तं श्रीरामचन्द्रं प्राप्य सः वदति, यदा रामः पृच्छति को भवान्, तस्मिन् समये हनुमान् किं वदति, देहबुद्ध्या तु दासोऽस्मि, जीवबुद्ध्या त्वदंशकः, आत्मबुद्ध्या त्वमेवाहम् इति मे निश्चिता मतिः। तर्हि तत्रापि अहम् इति पदं प्रयुक्तम्। अहम् आदिसाक्षी। एवं प्रकारेण अत्र परमात्मना आदिसाक्षिरूपेण यस्य ग्रहणं कर्तव्यमस्ति, अहं पदार्थेन यस्य ग्रहणं कर्तव्यमस्ति तदस्माभिः ज्ञेयं वर्तते। अत्र अहं पदार्थेन अहङ्कारः न स्वीकर्तव्यः। अस्मासु अज्ञानरूपेण यदि एकम् अहं तत्त्वं तिष्ठति, अस्मासु सर्वेषु अहं भावः तिष्ठति, तर्हि तस्य अहं भावस्य अत्र चर्चा नास्ति। अहं पदार्थस्य सम्यक् प्रकारेण निरूपणं कृतं वर्तते अत्र भगवत्पादैः। अस्माभिः तत् स्वीकर्तव्यं वर्तते। ब्रूते यजो नित्य इति श्रुति स्वयं, स्वयम् इति बहु सम्यक् शब्दः पुनः प्रयुक्तः वर्तते। स्वयं श्रुतिः अर्थात् अन्यः कश्चित् कथयति यत् अर्थात् पौरुषेयं वाक्यमिदं नास्ति, अपौरुषेयं वाक्यं वेदः, पौरुषेयं वाक्यं पुराणम्, एवं प्रकारेण उक्तमस्ति। तर्हि अपौरुषेयं वाक्यं स्वयं श्रुतिः कथयति, अर्थात् यद् अपौरुषेयं वाक्यमस्ति तस्मिन् वाक्ये एव इदं प्रयुक्तं वर्तते। इदं पदं प्रयुक्तमस्ति, अहं पदार्थः प्रयुक्तः वर्तते। सप्रत्यगात्मा प्रत्येकस्मिन् शरीरे यद् आत्मतत्त्वम् अहं पदार्थरूपेण विराजते तस्य अत्र चर्चा अस्ति। तस्मिन् विषये इदं प्रोक्तमस्ति, अस्माभिः तत् स्वीकर्तव्यमस्ति। सदसद् विलक्षणः, अत्र विलक्षणः इति भावः प्रदत्तः। सत् स्थूलम्, असत् सूक्ष्मम्। स्थूलं नाम द्रष्टुं शक्यते, असत् अर्थात् सूक्ष्मं यद् द्रष्टुं न शक्यते, पूर्णरीत्या अनुभूतिं कर्तुमपि न शक्यते। अहम् एकं विचारम् उपस्थापयामि, भवन्तः विचारयन्तु तस्मिन् विषये। 84 लक्षपरिमिताः योनयः सन्ति। एतस्मिन् भूतले कः जीवः कुत्र अस्ति, एवं च सः जीवः बुभुक्षितः अस्ति इति ज्ञात्वा तत्र भोजनं कः प्रापयति इति कया रीत्या अवगन्तुं शक्यते। भवन्तः यावन्तः बुद्धिशालिनः सन्ति, किन्तु तत्र भवतां बुद्धिर्गमिष्यति, मम तु न गच्छति। यद् कया रीत्या सः समुद्रे भोजनस्य व्यवस्थां करोति बुभुक्षितस्य जीवस्य कृते, एवं च कः वृक्षे पुनश्च भोजनस्य व्यवस्थां करोति। कश्चित् गर्ते भवति, कश्चित् गर्भे भवति, कश्चित् गुहायां भवति। कुत्र कुत्र जीवाः सन्ति अन्विष्य अन्विष्य तेभ्यः सर्वेभ्यः भोजनं देयमस्ति, कः दातुं शक्नुयात्। कया रीत्या अत्र संशोधनं कर्तुं शक्यते, कया रीत्या इदं ज्ञातुं शक्यते यद् एवं प्रकारेण जातमस्ति इति, अनेन प्रकारेण अनेन भोजनं प्रापितमस्ति इति कया रीत्या ज्ञातुं शक्यते। बुद्धेः विषयः एव नास्ति। यः आस्तिकः अस्ति सः तु तथैव करिष्यति यदयं विश्वम्भरः एव सर्वं कर्तुं शक्नोति। यो हि विश्वम्भरो देव स भक्तान् किमुपेक्षते। भोजनाच्छादने चिन्तां वृथा कुर्वन्ति वैष्णवाः, यो हि विश्वम्भरो देव स भक्तान् किमुपेक्षते। स एव भोजनस्य व्यवस्थां करोति सर्वेषां जीवानां। यस्मै सः दातुम् इच्छति यथा कथमपि सः ददाति। सः दातुमिच्छति अर्थात् सर्वेपि भोजनं प्राप्नुवन्ति इति न, नान्यथा भवन्तः वक्ष्यन्ति यदस्माभिस्तु ज्ञातं केवलं मनुष्याः एव 7,000,000,000 मनुष्याः तादृशाः सन्ति भूतले ये प्रतिदिनं बुभुक्षिताः एव स्वपन्ति। तर्हि भवन्तस्तु कथयन्ति योगक्षेमं वहाम्यहमिति परमात्मा वदति। भवतु 7,000,000,000 जनाः भोजनं प्रतिदिनं न प्राप्नुवन्ति, किन्तु मनुष्याः सन्ति बुभुक्षितत्वेन तेन स्थातव्यमस्ति इति अभ्यासः तस्मै वर्तते, तेभ्यः वर्तते इति कृत्वा तेषां भागे
यद् भोजनमस्ति तद् भोजनं स्वीकृत्य अन्यस्यां योन्यां ये जीवाः सन्ति तत्र भोजनं प्रापणीयं भवति इति कृत्वा परमात्मा मनुष्याय एव शास्त्रमाध्यमेन उपवासव्यवस्थां कृतवान्। उपवासव्यवस्था कस्मै वर्तते? मनुष्याय अस्ति। अन्ये जीवाः बुभुक्षिताः भवन्ति चेत् एकः जीवः अन्यस्मै जीवाय तथा न कथयति यदद्य मम उपवासः अस्ति, अद्य मम एकादशी अस्ति, भवतु अद्य तु द्वादशी वर्तते किन्तु मया पारणा कर्तव्या अस्ति, एतादृशं तु न भवति। ते तु न जानन्ति। असंस्तव स्मिताहारस्तन्यत्र स्निग्धतोदकं त्वत्स्मृति मधुरोद्गारः पारणा पोषितस्य मे इति तु न ते वदन्ति, न अवगच्छन्ति। कदाचित् ते परस्परं वदन्ति चेदपि वयं न अवगच्छामः। यदेका पिपीलिका अन्यस्मै जीवाय कथयति यद् गतदिवसे मम तु एकादशी आसीत्, अद्य द्वादशी अस्ति, एतादृशः कदाचित् तयोर्मध्ये वार्तालापस्तु स्यात्, किन्तु अस्माभिः न अवगम्यते। तेषां भाषा विलक्षणा भवति। यथा श्रीमद्भागवत महापुराणे किमर्थं कथयामि? पर्यासाय नास्ति, एतादृशं वर्णनं शास्त्रेषु नास्ति, एतदपि नास्ति। श्रीमद्भागवत महापुराणे पंचमस्कन्धे यदा सः भरतः मृगयोनिं प्राप्तवान्, मृगयोन्यामपि तत्र लिखितमस्ति वेदव्यासेन, मृगयोन्यामपि सः मृगः पश्चात् एकादश्यां तृणं न खादति स्म। पूर्वस्मृतिः आसीत्, जातिस्मरत्वेन सः जानाति, विचारयति। नान्यथा मृगः अस्ति, पञ्चाङ्गं नास्ति, कश्चित् उपदेष्टा नास्ति, तथापि सः मृगः कथं जानाति, कथं ज्ञातुं शक्नोति यदद्य एकादशी अस्ति इति? किन्तु तथापि एकादश्यां तस्य तृणग्रहणं नासीत्, अन्नं न स्वीकरोति स्म। अस्माभिः तत्र पठितमस्ति, वयं पठितुं क्षमाः, तत्र श्रीमद्भागवत महापुराणे वर्तते एव। तर्हि एवं प्रकारेण सर्वेषु पशुषु परमात्मना इयम् एका बुद्धिः, विशिष्टा बुद्धिः, अयम् एकः विशिष्टः भावः, अनुभूतेः एका कक्षा परमात्मना सर्वेषु स्थापिता वर्तते। अस्माभिः तस्य विचारः कर्तव्यः भवति। अन्येषां जीवानां विचारः अस्माभिः क्रियते वा न क्रियते, अस्माभिस्तु विचारः कर्तव्यः, स्वस्मै विचारः कर्तव्यः यदत्र आदिसाक्षिरूपेण अहं पदार्थः परमात्मने अस्ति इति। अस्तु, कालः सञ्जातः इति कृत्वा अयं जनः पुनः द्वाभ्यां श्लोकाभ्याम् अत्रैव विरमति। एवं च इदं सत्रं भगवच्चरणयोः समर्पयति। धर्मस्य विजयो भूयाद् धर्मस्य पराभवः, प्राणिनां चैव सद्भावः भूयाद् विश्वस्य मङ्गलं। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। ॐ